पदजे हर हर महादेव। जय कर्पकविनाशकं भजे महागणपते। वल्लीदेवसेनास्कान्धस्मरणं जय जय सुब्रह्मण्यो। सित्सभेशा शिवशितं भरमुणभः जय जगदम्बिके। தென்னாட்டுடைய சிவனே போற்றி, எந்நாட்டவர்க்கும் இறைவா போற்றி போற்றி। जय माता भुवनेश्वरी देवी की जय। हृद्यास्महं जैर्नमसोपसत्या मित्रं देवं मित्रतेजन्नोस्तनूरातान् हविषा वर्धयन्तः सदञ्जीवेमिदरदस्य वीराः सर्वेषां देवी प्रसादेन दीर्घायुष्यमस्तु। நமஸ்காரம். Welcome to Sahasrara Divine Rituals. Today we are going to perform the Vasanta Navaratri special, day 3, Saubhagya Panchadasi Mantra Pallava Bhuvaneshwari Tirusati Puja. We are going to start with Lord Ganesha Puja, then Puja Sankalpa, then Bhuvaneshwari Tirusati Puja. So now our Gurukul start with Lord Ganesha Puja. Om Shri महागणपतये नमः। शुक्लां भरतरं विष्णुं श्रीवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेते सर्वविघ्नोपशान्तये भूप्राणाराजं य अमृतं ब्रह्मा भूर्भुवस्वरों ममोभात्त समस्ते दुर्दक्षयद्वारा श्री परमेश्वराग्नजा परमेश्वर प्रीत्यर्थं तदेव लग्नं सुधिरं तदेव ताराफलं चन्द्रफलं तदेव विद्याफलं दैवफलं तदैव लक्ष्मीपते ते वाणीपते ते गौरीपतेश्च अङ्घ्रियुगं स्मरामि अद्य करिष्यमाणस्य कर्मणः आरम्भात् पूर्तिकालपर्यन्तं निर्विघ्नेन परिसमाप्त्यर्थम् आदौ विघ्नेश्वरपूजां करिष्ये। अक्षतानुत्तरतो निरस्य अभवुपस्पृश्य अर्घ्यपात्रं गन्धपुष्पाक्षतैरलङ्कृत्य आभोवायतकं सर्वं विश्वाभूतान्यावप्राणावापसभाभो अन्नभाभोऽमृतभावसम्राडाभो विराडावस्वराडावच्छन्दाहुष्या भोजो दीहुष्याभो यजुहुष्यावदत्यमाव सर्वा देवताभो भूर्भुवस्वराभवो गन्धद्वारान्तुरादृढां नित्यपुष्टाङ्गरीषिणीं ईश्वरीहिं सर्वभूतानां तामिहोपक्वजे सृजं योपां पुष्पं वेधा पुष्पवान् वजावाहन् पशुमान् भवति चन्द्रमावाभां पुष्पं पुष्पवान् वजावाहन् पशुमान् भवति। ओम इत्यादि प्रणवेन सप्तदा सम्पूज्य मिन्द्रजास्त्रकवचाभ्य रक्षाकुण्ठने विधाय दज्जलैः गणपतिबिम्बं देवताबिम्बं च प्रोक्ष्य पूजामण्डपं च प्रोक्ष्य पूजाद्रव्याणि च प्रोक्ष्य स्वात्मानं च प्रोक्ष्य सर्वं शुचिः आगमार्थं तु देवानां गमनार्थं तु रक्षसां गुरुगण्डारं तत्र देवताः क्वाणलाञ्चरमिति घण्टानादं कृत्वा सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते ऐश्वर्यमाजुरारोग्यं मङ्गलं देहि मे शुभे। दीपदेव्यै नमः, दीपमहालक्ष्मी नमः। प्रार्थनापूर्वकनमस्कारान् समर्पयामि। ॐ श्रीकान्धत्रिगिरोभवन्द्युतवनस्कन्धेन्द्रुनन्द्यादयः प्राचीराङ्कुर्वोऽपि यश्च करुणालेशाद्गदा गौरवं त्वं सर्वाधिगुरो वनोक्यवपुषो मन्दस्मितालङ्कृतौ चिन्मुद्राङ्घितमुद्रपाणिनलिनं चित्ते शिवं कुर्महे। नमस्वेधापिताराजनानागमविधाजने कैवल्यकल्पगुरवे कल्याणगुरवे नमः। गुरुचरणारविन्दाभ्यां नमः। सामान्यर्गजनागणबिम्बवर्ग्यावनासंरक्षकवचमन्त्रेणापगुण्ठ्य ॐ घां आधारशक्तजे नमः। ॐ घां अनन्तासनाज नमः। ॐ घां धर्मगन्धाज नमः। ॐ घां ज्ञाननालाज नमः। ॐ घां वैराग्यकेसराज नमः। ॐ घां ऐश्वर्यकर्णिकाज नमः। ॐ घां पद्मासनाज नमः। पद्मस्योपरि ॐ ग्लां ग्लौं गं गणपत्यासनाज नमः। ग्लां ग्लौं गं गणपतिमूर्तजे नमः। ॐ लम्बोधरं श्यामनिपुं गणेशं कुटारमक्षस्य च मूर्ध्वगाभ्यां सलड्भुकं दन्तपदकराभ्यां वामेतराभ्यां च तदा नमेटे। ग्लां ग्लौं गं गणपतये नमः। विद्यादेहाय रमणेत्रेभ्यो नमः। ॐ गणानाहं त्वा गणपतिहुं हवामहे कविं कवीनामुभमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्नोतभिस्सेदसादनं गुरुपतिट्टमार्गेण मूलमन्त्रेण वाक्य आवाहनस्थापन सन्निधान सन्निरोधन दिग्बन्धनवकुण्ठन ताडत्र जयधेनु गणेशप्रियपाशाङ्कुश नमस्कारमुद्रां गं गणपतये नमापाद्यं गं गणपतये सुतामुखे आचमनत्रयं गं गणपतये स्वाहा शिरसि अर्घ्यमेकं गं गणपतये औषधशुद्धोदकस्नानं गं गणपतये सुधा स्नानानन्तरमाचमनीयं वस्त्रैज्ञविद उत्तरीय आभरणगन्धपुष्पाक्षतैः अलङ्कृत्य सर्वोपचारैः सम्पूज्य ॐ सुमुखाय नमः। ॐ एकदन्ताय नमः। ఓం కపిలాయ నమః ఓం గజకర్ణకాయ నమః ఓం లంబోదరాయ నమః ఓం వికటాయ నమః ఓం విఘ్నరాజాయ నమః ఓం విరాజకాయ నమః ఓం ధూమకేతవే నమః ఓం గణాధ్యక్షాయ నమః ఓం బాలచంద్రాయ నమః ఓం గజారణాయ నమః ఓం వక్రతుండాయ నమః ఓం శూర్పకర్ణాయ నమః ఓం హేరంభాయ నమః ఓం స్కంధపూర్వజాయ నమః ఓం శ్రీ విద్యా వాంఛాకల్పలతా మహాగణాధిపతయే నమో నమః. నానావిధ పరిమళ పత్రపుష్పాణి సమర్పయామి ధూపదీప నివేద్యాతినారాధ్య. ఓం ధూరసి దూర్వధూర్వంతందూర్వతంయోస్మాన్ దూర్వదితందోహోర్వజం భజం ధూర్వామస్త్వం దేవానామసి సస్మితవం వప్రితవం దుష్టతవం వన్హితావం ఆఘ్రానార్థమగనాశనకరోజం నాసికాజాం సుగంధధూమాఘ్రాపజామి సాధ్యం త్రివర్తి సంయుక్తం వన్నినా యోజితం మజా గృహాణమంగళం దీపం త్రైలోక్యతిమిరాపహం దీపం దర్శయామి ధూపదీపానంతరమాచమనీయం సమర్పయామి నైవేద్యం ప్రోక్ష పరిశిష్య అస్త్రాజ ప్రోక్ష కవచాజ పరిషించ ఊర్ధ్వవస్తుపః ఫలేన ఫలితం సర్వం త్రైలోక్యం చ చరాచరం వరస్యాశ్చ ప్రదానేన సమరాశ్చ మనోరథాः. శ్రీ విద్యా వాంఛాకల్పలతా మహాగణపతయే నమో నమః. ఇదం అమృతోపహారం కదలీఫలం నివేదయామి అనంతరమాచమనీయం సమర్పయామి భూర్భువస్సువః పూకీఫలసమాయుక్తం నాగవల్లితరేరుకం కర్పూరచూర్ణసంయుక్తం తాంబూలం ప్రతిగృహ్యతాం కర్పూరతాంబూలం నివేదయామి అనంతరమాచమనీయం సమర్పయామి అత కర్పూరజ్యోతిః. ఓం నమో వ్రాధపతయే నమో గణపతయే నమః ప్రమదపతయే నమస్తే స్త్రంభోదరాయ ఏకదంతాయ విఘ్నవినాశినే శివసుతాయ శ్రీవరదమూర్తాయే నమో నమః. శ్రీ విద్యా వాంఛాకల్పలతా మహాగణపతయే నమో నమః. కర్పూర నీరాజనం సందర్శయామి అనంతరం ఆచమనీయం సమర్పయామి దివ్యరక్షాన్ ధారయామి. ఓం హర. Please take the Karpura Arati. योऽपां पुष्पं वेधा पुष्पवान् प्रजावाहन् पुसुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावाहन् पुसुमान् भवति यजेभं वेता योपामायतनं वेधा आयतनवान् भवति. महागणपतये महावेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि गणपतिं प्रार्थ्य. ఓం సుముఖశ్చేకదంతశ్చ కపిలో గజకర్ణకः లంబోదరశ్చ వికటో విఘ్నరాజో వినాయకः ధూమకేతుర్గణాధ్యక్షో బాలచంద్రో గజారణः వక్రతుండः శూర్పకర్ణో హేరంబస్కంతపూర్వజः కళాసంఖ్యాని నామాని యః పఠేత్ శృణుయాదపి విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తథా సంక్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే. మంత్రహీనం క్రియాహీనం భక్తిహీనం గణాధిపా యత్పూజితం మయా దేవ పరిపూర్ణం తతస్తు తే. கணபதி என்றிடக் கலங்கிடும் வல்வினை கணபதி என்றிடக் காலமும் கைதொழும் கணபதி என்றிடக் கருமம் மாதலால் கணபதி என்றிடக் கவலைகள் தீருமே. வக்கரதுண்ட மகாகாஜே சூரியகோடி சமப்பிரபா அவிக்னம் குருமே தேவா சர்வகார்யேஷு சர்வதா. மகாகணபதயே நமோ நமः. அனந்தகோடி பிரார்த்தன தக்ஷ நமஸ்கார புஷ்பாஞ்சலிம் சமர்ப்பஜாமி சத்திரசாமர சமஸ்தோபச்சாரார்த்தே அக்ஷதான் சமர்ப்பஜாமி அனஜா பூஜயா ஸ்ரீவித்யா வாஞ்சா கல்பலதா மகாகணபதி प्रीयताम्. पुनरक्षदानाथाय कुट्टनं कृत्वा शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. ॐ भूः प्राणानायं च ममोपात्त समस्ते दुरितक्षयद्वारा श्रीपरमेश्वराज्ञया परमेश्वरप्रीत्यर्थं शिवशम्भोराज्ञेय प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे सकाब्दे अस्मिन् वर्तमाने व्यवहारिके संवत्सराणां मध्ये स्वस्ति श्रीमङ्गलकर क्रोधिनाम संवत्सरे उत्तराजने शिशिर ऋतौ मीनमासे शुक्लपक्षे मङ्गलतृतीयायां सुपतितौ वासरः वासरस्तु अद्य सोमवासरयुक्तायाम् अपभरणी नक्षत्रसंयुक्तायां शुभयोग शुभकरण एवं गुणसद्गुणसकलविशेषेण विशिष्टायाम् अस्यां वर्तमानायां तृतीयायां शुभदितौ अस्य देवदेव्याः महादेव्याः श्रीमदखिलाण्डकोटि ब्रह्माण्डनायक्यायाः जगज्जनन्याः जगद्रक्षणदीक्षितायाः दुर्गालक्ष्मी सरस्वती त्रिगुणात्मकस्वरूपिण्यायाः मङ्गलसौभाग्यदेवतायाः श्रीविद्या ललिता महात्रिपुरसुन्दर्यम्बिका प्रीत्यर्थं प्रसादसिद्ध्यर्थम्. Now, We are going to perform the Puja Sankalpa for devotees. Shivram and family. Kashyapa Gotram, Chitra Natchatram, Tulam Rasi, Shivram. अस्य यजमानस्य सह कुटुम्बस्य। Abhayambika and family. Naitrapa Kashyapa Gotram, Ashta Natchatram, Kanya Rasi, Abhayambika. अस्य यजमानस्य सह कुटुम्बस्य। Aniruddha and family. Kausika Gotram, Revati Natchatram, Meena Rasi, Aniruddha. अस्य यजमानस्य सह कुटुम्बस्य। अपभरणी नक्षत्रे मेषरासौ जातं लोकेश नामधेयं, शतभिषण नक्षत्रे कुम्भरासौ जातं सुजन नामधेयं, जन्मनक्षत्रे जन्मरासौ जातं सहस्रारा डिवैन् रिचुअल्स् नाम्नालङ्कृतानाम् आवयोः अस्माकं सह कुटुम्बानां क्षेमस्थैर्य धैर्यशौर्य वीर्यपचक अभज भाग्य आयुः आरोग्य आनन्द ऐश्वर्याणाम् अभिवृद्ध्यर्थम् अरोग दृढगात्रता सिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसाद सिद्ध्यर्थं सिद्धलक्ष्मी वल्लभा समेत लक्ष्मी गणपति श्री वल्ली देवसेना समेत शिवसुब्रह्मण्येश्वर श्रीविद्या वाञ्छाकल्पलता महागणपतेः श्रीमत् बाला त्रिपुरसुन्दर्यम्बिका श्री महावाराह्यम्बिका क्षेत्रबाल वडुकनाथ भैरवस्वामिन्नः आदित्यादि नवग्रह देवताः नन्दिकेश्वर श्री साम्भ परमेश्वर इत्यादि परिवार देवता सीताजी श्रीविद्या ललिता महात्रिपुरसुन्दरी भुवनेश्वरी राजराजेश्वरी पराभट्टारिका परिपूर्ण कृपाकटाक्षद्धर्थं विशेषता अद्यदिन आराधित श्री सौभाग्य भुवनेश्वरी अंबिका परिपूर्ण कृपाकटाक्षद्धर्थं कृपाकटाक्ष प्रसादेन सर्वेषां भक्तमहाजनानां च इतः पूर्वं क्रियमाणानाम् इदानीं करिष्यमाणानां समस्तकार्येषु निर्विघ्नता सिद्ध्यर्थं समस्तकार्येषु मध्ये सम्भावित समस्त विघ्नछेदनपूर्वकं कार्येषु तामसदोषनिवर्तिपूर्वकं कार्येषु सर्वत्र सर्वदा सर्वदा अनुकूलवरप्रसादसिद्ध्यर्थं सकलविध अन्तर्दृष्टि बहिर्दृष्टि हितदृष्टि अहितदृष्टि नेत्रदृष्टि अनुकूलदृष्टि प्रतिकूलदृष्टि कुटुम्बदृष्टि व्यापारदृष्टि बन्धुजनदृष्टि वाग्दृष्टि परदृष्टि राजदृष्टि मित्रदृष्टि शत्रुदृष्टि दृष्टिदृष्टि इत्यादि समस्तरूपेण दृष्टिबाधा दृष्टि उपद्रवाणां एतक्षणेन निवारणफलसिद्ध्यर्थं समस्तरूपेण अन्तश्शत्रु बहिश्शत्रु हितशत्रु अहितशत्रु नेत्रशत्रु अनुकूलशत्रु प्रतिकूलशत्रु कुटुम्बशत्रुवादि सकलविध शत्रुबाधा निवारणफलसिद्ध्यर्थं समस्त शत्रूणां प्रयुक्त मंत्र तंत्र यंत्र विषचूर्ण मोहन स्तंभन मारण उच्चाटन बंधन इत्यादि अष्टकर्म प्रयोगादि शत्रुपद्रवाणाम् एतक्षणेन निवारणफलसिद्ध्यर्थं श्री भुवनेश्वरी अंबिका परिपूर्ण कृपाकटाक्ष प्रसादेन सकलविध परमंत्र परतंत्र परयंत्र परविद्यानां छेदनार्थम् आत्ममंत्र आत्मतंत्र आत्मयंत्र आत्मपूजानां फलितप्राप्तिसिद्ध्यर्थं तत्फलितेन भक्तजनस्य वशं स्वीकरणप्राप्त्यर्थं सर्वेषां भक्तमहाजनानां सह कुटुम्बानां क्षेमस्थैर्य धैर्य शौर्य वीर्य वचक अभज भाग्य आजुः आरोग्य आनन्द ऐश्वर्याणाम् अभिवृद्ध्यर्थं रोक दृढगात्रता सिद्ध्यर्थं सकलविध दुःस्वप्न दुःसगुण दुर्गति दौर्मनस्य दुर्भिक्ष दुर्व्यसन दुस्सह दुर्यसांसि उद्वात ताभ विष भीतिमशत्रकार्तिं व्याधिं च नाशयतु मे जगतावधीश इत्यादि दुःखोपद्रवाणां निवारणबलसिद्ध्यर्थं समस्तरूपेण सङ्कट उपद्रवाणां निवारणार्थं मनस्सञ्चर निवारणार्थं मनक्लेश निवारणार्थं मनस्सोग निवारणार्थं मनश्चिन्ता निवारणार्थं क्षणे क्षणे मनसा शान्तिकर मनसा सन्तुष्टिकर मनसा सन्तोषकर प्राप्तिसिद्ध्यर्थं श्री भुवनेश्वरी अंबिका परिपूर्ण कृपाकटाक्ष प्रसादेन च युव युवतीनां च उचितकाल सत्कलत्र विवाह कल्याण परम्परा प्राप्तिप्राप्त्यर्थं तद्विषये सम्भावित विघ्न तामसदोषाणां निवारणफलसिद्ध्यर्थं श्री सौभाग्य भुवनेश्वरी अंबिका विशेष अनुग्रहेण च भक्त्राब्जैभाग्यलक्ष्मी करधल कमले सर्वदा धान्यलक्ष्मी दूर्दण्डे वीरलक्ष्मी हृदय सरसिजे पूर्णकारुण्यलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मी सरसगुणकणा आडम्बरे कीर्तिलक्ष्मीः जिह्वाग्रे सत्यलक्ष्मी भवतु मम सदा सर्वसाम्राज्यलक्ष्मीः इत्यादि षोडशमहालक्ष्मीनां सर्वेषां गृहेषु नित्यस्थिरधरप्राप्तिसिद्ध्यर्थं लक्ष्मीस्थिरधरप्रसादेन धनकनकवस्तुवाहन धेनु हिरण्य भुवनभोक्यकण्ठ साम्राज्यविच्छिन्न सन्तति चतुर्पराजक शतपीठ लक्ष्मीकटाक्ष प्राप्त्यर्थं सर्वेषां दम्पतीनाम् अन्योन्यैकमध्य प्राप्त्यर्थं सर्वेषां भक्तमहाजनानां च मनसि सङ्कल्पित समस्त प्रार्थनाः पूर्णफलितप्राप्तिसिद्ध्यर्थं भविष्यत्काले सदा सन्तोषकर सकल सौभाग्यकर सकल सम्पत्कर सकल श्रेयस्कर प्राप्तिसिद्धिद्वारा चैत्र वसंत नवरात्र्यां पुण्यकाल तृतीय दिन सायन्तनीय अस्मिन् समये अनुष्ठीयमान श्री सौभाग्य भुवनेश्वर्यम्बिका ध्यानावाहनादि श्री सौभाग्य पंचदशी मंत्रपल्लव भुवनेश्वरी। त्रिशति नामार्चन पूजां च अद्य करिष्ये। अक्षदानुत्तरतो निरस्य अभवुपस्पृश्य। ॐ गणानाहं त्वा गणपतिहुं हवामहे कविं कवीनाम् उपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्नोदभिस्सेदसाधनम् अस्मादिम्भाद महागणपतिं भजामि शोभनार्थे क्षेमाय पुनरागमनाय च। ॐ क्षत्रस्य राजा वरुणोदिराजः नक्षत्राणाकं शतभिषक् वसिष्ठः तौ देवेभ्यः कृणुतो दीर्घमायुः महागणपतिप्रसादफलसिद्धिरस्तु। Please take the Mahaganapati Puja Prasada. सामान्यार्घ्यजलेन महामेरुबिम्बमर्घ्यावना संरक्ष कवचमन्त्रेणापकुण्ठ्य। ॐ अधक्कूर्मशिलासीनां क्षीरोदशितविग्रहं वेदिकामूले धर्माजन्मः ज्ञानाजन्मः वैराग्याजन्म ऐश्वर्याजन्मः पूर्वादिक्रमेण वैकर्तनाजन्मः विवस्वते नमः मार्ताण्डाजन्मः भास्कराजन्मः रभजे नमः लोकप्रकाशकाय नमः लोकसाक्षिणे नमः त्रिविक्रमाय नमः आदित्याय नमः अंशुमारिणे नमः महासूर्याय नमः दिवाकराय नमः विदित्वाय नमः स्तम्भेषु सप्तत्वाय नमः शेषु वायुतत्वाय नमः तृणेषु आकाशत्वाय नमः तरङ्गेषु जाह्नव्यै नमः तर्पणेषु वासुकिने नमः दर्पमालाजां वासुकिने नमः पश्चादुभवेद्यन्तराळे कुन्धयन्तु वर्णां तबलां दृढनेत्रां कोडीरहारां वरदा भजे च वासाङ्कुशौ च दक्षिणवावहस्ते आधारशक्तिं रविचन्द्रमौलिम्। ॐ अधक्कूर्मशिलासीनां क्षीरोदशितविग्रहां मौलोबीजाङ्गुराकारां वरदां प्रियप्रदां पाशाङ्कुशधरां शक्तिं कृजामाधाररूपिणीम्। ॐ ह्रीं आधारशक्तये नमः आधारशक्तिं तं पूज्ये। ॐ पूर्वादि अनन्ताय नमः वासुकिने नमः दक्षकाय नमः कार्गोडकाय नमः आग्नेयादि शङ्खभालाय नमः गुलिकाय नमः पद्माय नमः महापद्माय नमः तन्मध्ये अनन्तासनाय नमः पृथ्वीगन्धं गलान्धैकनालकं भावकण्टकं शुद्धमाजा महापद्ममनेकदलसङ्कुलं तन्मध्ये गमनं देशं व्याप्य स्थितं त्वतः ध्यात्वा ब्रह्मशिलामध्ये यजेद्देवम् उमासने अनन्तं नीलसङ्कासं सहस्रमणिमण्डितं हृदयाञ्जलिसंयुक्तं एकवक्त्रं चतुर्भुजम्। ॐ हरिं अनन्तासनाजिर्वत्य अनन्तासनं सम्पूज्य तदूर्ध्वे विचित्रकेसरिप्रज्ञान अन्योन्यं पृष्ठदर्शनः कृतत्रेधातुरूपेण उमास्यासनपादुकान् चितकाश्मीरदालाली सारसिंहाकृतिस्मरन् आग्नेयाधीशपर्यन्तं कोणेषु च गदाक्रमं धर्माजन्मः ज्ञानाजन्मः वैराग्याजन्मैश्वर्याजन्मः कृष्णस्वेदं पूर्वबाहे स्वेदरक्तं दक्षिणे रक्तं पीतं पश्चिमतः पीतकृष्णमुदग्दिशि चत्वारि गात्रकाण्यैवमनन्देशफलानि तु पूर्वादिषु अधर्माजन्मः अज्ञानाजन्मः वैराग्याजन्मः नैश्वर्याजन्मः दक्षिणोत्तरमध्येषु राजसाजन्मः तामसाजन्मः साध्विकाजन्मः तन्मध्ये सिंहासनाजन्मति सिंहासनं सम्पूज्य तदूर्ध्वे ॐ भूतरूपेण कोणेषु पादाकृतयुगाधेका रक्तशुक्लप्रभंस्रं श्यामं च युगवर्णकम्। ॐ कृतयुगाजन्मः त्रेधायुगाजन्मः त्वाभरयुगाजन्मः कलियुगाजन्मः अव्यक्तो नियतिकालः कलाचेति चतुष्टजम् अव्यक्तस्फटिकावासो नियतिस्साञ्चनत्युतिः कालो दाडिमिपुष्पावः कलापिन्नाञ्चनप्रभा प्राकादिष्पालिका प्रोक्ताः मध्यपादस्तु केशवः। पूर्वादि अव्यक्ताजन्मः नियतजे नमः कालाजन्मः कलाजी नमः मध्ये केशवाजन्मः नैरुद्यामधस्तनाय नमः ईशान्याम् ऊर्ध्वस्तनाय नमः मध्ये योगासनाय नमः योगासनं सम्पूज्य तदूर्ध्वे माणिक्यसदृशं गन्धं नालं नीरसमप्रभम् अङ्कुरन्दप्रभालाभं तलं वैरजतप्रभं केसरं हेमवर्णाभम् अग्रे मुक्तावलीयुतम्। पूर्वादि गन्धाजन्मः बीजाजन्मः अङ्कुराजन्मः नालाजन्मः कण्टकेभ्यो नमः दलेभ्यो नमः उपतलेभ्यो नमः केसरेभ्यो नमः बीजेभ्यो नमः। ॐ तप्तसामी करच्चाजां पञ्चाशद्बीजकर्पितां केसरारां षष्ट्यां कर्णिकां पुचके ततः कर्णिकाजीर्वः बीजेभ्यो नमः तदुपरिमाजन्मः पूर्वादि ईशान्तदलकेसरेषु। ॐ ह्रीं ब्राह्मजी नमः माहेश्वरजी नमः कौमारजी नमः वैष्णवजी नमः वाराह्यै नमः माहेन्द्रै नमः चामुण्डाय नमः महालक्ष्म्यै नमः। ॐ सूर्यमण्डलाय नमः दिपाजी सरस्वत्यै नमः सोमण्डलाय नमः दिपाजी महालक्ष्मी नमः वह्निमण्डलाय नमः दिपाजी पार्वत्यै नमः शक्तिमण्डलाय नमः दिपाजी अघोरशक्त्यै नमः। एवं श्री भुवने सौभाग्य भुवनेश्वरी अम्बिकासनाय नमः सौभाग्य भुवनेश्वरी अम्बिकामूर्तये नमः इत्यासनं विभाव्य समस्तन्यासादिकं न्यसेत्। ॐ हों ॐ ॐ हरां। ईशान उमाजी नमः, तत्पुरुषगौर्जै नमः, अघोरगङ्गाजै नमः, वामदेवगणाम्बिकाजै नमः, सत्योजात अम्बिकाजै नमः। ओं शान्तिदेतकलाय नमः मूर्तिने, ओं शान्तिकलाय नमः वक्त्रे, विद्याकलाय नमः हृदये, प्रतिष्ठाकलाय नमः नाभौ, निवृत्तिकलाजै नमः पादयोः। ओं नमः मूर्तिनि हृल्लेखाय नमः मुखमण्डले, विद्महे नमः कण्ठे, ओं स्थिरसुन्दर्यै नमः हृदये, धीमहि नमः तन्नो नमोर्वोः भुवनेश्वरी नमः जान्वोः प्रचोदयान्नमः पादयोः। ओं श्रीं ह्रीं श्रीं भुवनेश्वर्यै नमः सर्वाङ्गेषु ध्यानं गुरुजात्। ॐ बालरविद्युतबिन्दुकिरीडां दुङ्खकुशां नजरत्रजयुक्तां स्वेरमुखीं वरदाङ्कुशपाशपीतिकरां प्रभजे भुवनेशीं विद्यादेहायै नमः नेत्रेभ्यो नमः। ॐ जातवेदसे सुनवाम सोममराधी यतो निदहातिवेतः सनः दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः यो माहाग्ने भागिनगुं सन्तवता भागं चिकीर्षति अभागमग्ने तं गुरु मामग्ने भागिनं गुरु। ॐ ऐं काये ईलह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ श्रीं ह्रीं श्रीं अस्मिन् महामेरुयन्त्रे सौभाग्यभुवनेश्वर्यम्बिकां ध्यात्वा आवाक्य आवाहन स्थापन सन्निधान सन्निरोधन दिग्बन्धन अपकुण्ठन ताळत्रज धेनु विशेषता योनि पद्म नमस्कारमुद्रां पदस्य देवी सर्वजगन्माते यावत् सूर्यचन्द्रापतारकं तावत्त्वं प्रीतिभावेन यन्त्रेऽस्मिन् सन्निधि भव इति विज्ञाप्य स्वाहदार्घ्यं दत्त्वा हृदयादिकरान्तस्थानेषु ह्रां हृदयाजर्मः ह्रीं शिरसे स्वाहा हुरुं शिखाजी वषड् ह्रैं कवचाज हुं ह्रौं नेत्रत्रजाज वौषड् हस्त्राजपट्मूढेन विभाव्य हस्त्राजर्म कवचाजर्मवकुण्ठे धेनुमुद्रां दर्शयित्वा महामुद्रजा परमीकृत्य ॐ ह्रीं भुवनेश्वर्यै नमः पादयोपाध्यद्वयम् ॐ ह्रीं भुवनेश्वर्यै स्वधा मुखे आचमनत्रयम् ॐ ह्रीं भुवनेश्वर्यै स्वाहा शिरसि अर्घ्यमेकम् ॐ ह्रीं भुवनेश्वर्यै वौषट् शुद्धोदकस्नानम् ॐ ह्रीं भुवनेश्वर्यै सुधा स्नानानन्तरमाचमनीयम् चन्दनाक्षतदूर्वाश्रीपुष्पहेमगोपीरमेकरोपविधकुण्डलाध्याभरणानि मनसा भक्त्या निवेद्य आत्मतत्त्वाजी नमः भुवनेश्वर्यै नमः विद्यातत्त्वाय नमः सौभाग्य भुवनेश्वर्यै नमः शिवतत्त्वाय नमः अधिपाजी सौभाग्य भुवनेश्वर्यै नमः इण्डादिपुष्पधामादिभिरलङ्कृत्य अस्त्रेण घण्टां घातयन्न मनोरथमुद्रां दर्शयित्वा ॐ ईशान उमाजी नमः तत्पुरुषगौर्जी नमः गौरगङ्गाजी नमः वामदेवगणाम्बिकाय नमः सत्योजातम्बिकाजी नमः हृदयाज वामिन्नीर्मः शिरसे नीलनीर्मा चक्रन्नीर्मा कवचाज पाशाङ्कीर्मः नेत्रेभ्यो खड्गिन्नीर्मास्त्राज गाम्भिन्नीर्माः ॐ पीठपार्श्वे अर्घ्यापना संरक्ष कवचमन्त्रेणापकुण्ठ्यानन्तधर्मज्ञान वैराग्येश्वरभङ्गस्य मध्ये पिडशक्त्यासनाय नमः पिडशक्तिमूर्तये नमः रक्तवर्णां ज्वरत्केशीं कट्कटकधारिणीं ध्यात्वा पीठेश्वरीं देवीं गन्धपुष्पादिनार्चयेदावाहनाद्योनिमुद्रां दर्शयित्वा अर्घ्यं दत्त्वा ॐ ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ॐ श्रीं ह्रीं श्रीं सौभाग्यभुवनेश्वर्यै नमः पुनर्मूलेन ध्यात्वा वाक्यावाहनस्थापन सन्निधान सन्निरोधन दिग्बन्धनपकुण्ठताळत्रज धेनो सेटता योनिभत्व नमस्कारमुद्रां पदस्यां सर्वेषां भक्तमहाजनानां च सकलकष्टनष्टादीनां निवृत्तिपूर्वकं सदा सन्तोषकरप्राप्त्यर्थं मनसि सङ्कल्पितसमस्तप्रार्थनाः पूर्णफलितप्राप्तिसिद्ध्यर्थम् इति काम्यानि विज्ञाप्य आवरणपूजार्थं प्रार्थ्य देवदेव जगन्माते जगदानन्दकारिणि आवरणपूजा प्रवृद्धोऽहम् अनुज्ञां देहि मे शिवे इति प्रार्थ्य प्रथमावरणे ईशानमूर्धादिभ्यो उमादिभ्यो नमः द्वितीयावरणदेवताभ्यो नमः तृतीयावरणदेवताभ्यो नमः तुरीयावरणदेवताभ्यो नमः पञ्चमावरणदेवताभ्यो नमः एतेषां पञ्चासनपञ्चमावरणदेवता विशिष्टाय साङ्कायिक सायुधाय सशक्तजय सपरिवाराय सर्वालङ्कारभूषिताय मन्त्रपदवर्णभुवनतकुलागर्पिताजै ॐ ह्रीं सौभाग्यभुवनेश्वर्यै नमः। अस्मिन् महामेरुयन्त्रे सुखं चरन्दट्टन्दु स्वाहा। आवाक्य आवाहन स्थापन सन्निधान सन्निरोधन दिग्बन्धनपकुण्ठन ताळत्रकिधेनो पद्मयोनि नमस्कार मुद्रां पदस्य अर्घ्यं दत्त्वा धूपदीपनैवेद्यादिनाराध्य दशद्रव्यसमायुक्तं सुगन्धं च सुमनोहरमाग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूमाग्रापजामि साध्यं त्रिवर्तिसंयुक्तं वह्निना योजितं मजा गृहाणमङ्गलं दीपं त्रैलोक्यतिमिरापहं सौभाग्यभुवनेश्वर्यै नमः। ज्ञानप्रदो जयदीपं दर्शयामि। धूपदीपानन्तरमाचमनीयं समर्पयामि। अस्त्राज प्रोक्ष्य कवचाज परिषिञ्च्य। अमृते अमृतोद्भवे अमृतेश्वरी अमृतवर्षिणि अमृतं प्राशय प्राशय स्वाहा। सौभाग्यभुवनेश्वरी स्वाहा। इदम् अमृतोपहारं निवेदयामि। अनन्तरमातपनीयं समर्पयामि। अथ कर्पूरज्योतिः। ॐ रल्लेकाजी विद्महे भुवनेश्वरी धीमहि तन्नः शक्तिः प्रचोदयात्। सौभाग्यभुवनेश्वर्यम्भादीर्महाकर्पूरनीराजनं दर्शयामि। अनन्तरमाचमनीयं समर्पयामि। रक्षां धारयामि। ॐ हर। Please take the Karpura Arati. अदे बालात् सौभाग्य पंचदशी महामन्त्रपल्लव भुवनेश्वरी त्रिशतनामार्चनपूजाः। ॐ देवीं ध्यायेत्। आध्यामशेषजननीम् अरविन्दजोडे विष्णो शिवस्य बहु प्रतिपादयित्रीं सृष्टिस्थितिक्षयकरीं जगदां तजाडां ध्याये हृदा विमलजान् वहमम्बिके त्वाम्। ॐ ह्रीं ह्रीमिति प्रतिदिनं जपतां तपाख्यां किं नाम दुर्लभमह त्रिपुराधिवासे मालाकिरीटपदवारणवारणीया तान् सेवते वसुमती स्वजमेव लक्ष्मीः। ॐ ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारप्रणवाकाराजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारप्रणवात्मिकाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपीठमध्यस्थाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारप्रणवार्तदाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारभत्वनलजाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारार्णवनाटिकाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारभालतिलकाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारमुकलोचनाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारलोचनान्तस्ताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारगृहदीपिकाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारवक्त्ररसनाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारधरुकोमलाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारतन्दिरलजाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारशशिशीतलाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारदुरकारूटाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपुरवासिन्डी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारवनमध्यस्थाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारवनकेशरण्यी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारवरसञ्चारण्यी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारवनकुञ्जर्जी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारशैलनलजाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारगृहवासिन्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काररससारज्ञाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारकुचकञ्चुकाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारनासाभरणाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काराम्बुजसञ्चलाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारनासिकाश्वासाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारकरकङ्कणाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारवृक्षकुसुमाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारतरुपल्लवाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपुष्पसौरभ्याजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारमणिभूषणाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारमन्त्रबलताजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारबलरूपिण्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारबलसारज्ञाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारगृहमङ्गलाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारमेकसलिलाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काराम्भरनिर्मलाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारमेरुल्लजाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारजपमालिकाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारहारपतकाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारहारभूषणाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारहृदयान्तस्ताजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारहृदयान्तस्ताजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारार्णमुक्तिकाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारयज्ञलजाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारहिमशैलजाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारमधुमाधुर्याजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपुविसंस्थित्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारदर्पणान्तस्ताजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारधर्मवासिन्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारविद्रुमलताजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारगृहवासिन्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारहृदयानन्दाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारसंसिद्ध्यै नमः। ॐ ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारमुखलावण्याजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपदनूपुराजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपञ्चशकनाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपदसञ्चाराजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारनादश्रवणाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारसुखभाषिण्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपादुकारूटाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारमृगलोचनाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारदशिखराजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपयसां नृतगे नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारबिन्दुनाथज्ञाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काररथपट्टिकाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काररथसारथ्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारदनिर्मिताजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपादविजयाजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारानलसंस्थिताजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारजगदाधाराजै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारक्षितरक्षणाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारहेम प्रतिमाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारकरपङ्कजाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारज्ञानविज्ञानाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारसुखवाहनाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारगात्रालङ्काराजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारमनुसिद्धिताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारपञ्जरसुखाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारपरतत्पराजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारजपसुप्रीताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारसदस्यस्थिताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारकूपसलिलाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारमृगवाहनाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारस्वर्गशोभानाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारभ्रूसुमध्यगाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारमुक्ताफलदाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारोदकनिर्मलाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारकिङ्किणीनादाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारकुसुमार्चिताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारकर्णिकासक्ताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं काराङ्गयौवनाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारमन्त्रान्तस्ताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारमनुश्चराजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारपुष्पभ्रमराजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारदरुशारिकाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारघण्टाभरणाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारज्ञानलोचनाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारहंसकवनाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारमणिधीतिकाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारकनकशोभाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारकमलार्चिताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारहिमशैलस्ताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारक्षितिपारण्ये नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारदरुमूलस्ताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारकमलेन्द्राजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारमन्त्रसामर्थ्याजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारगुणनिर्मलाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारविद्याप्रकटाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारध्यानधारिण्ये नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारगीतश्रवणाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारगिरिसंस्थिताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारविद्यासुपकाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारलनाशुभाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारविद्याश्रवणाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारविधिबोधनाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारहस्तिगमनाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारगजवाहनाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारविद्यानिपुणाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारश्रुतिभाषिण्यै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारजगवजगाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारजगकारिण्यै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारजङ्गमारूटाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारजगदाजिन्यै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपरतत्त्वज्ञाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपरबोधिन्यै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारेन्द्रजालज्ञाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कार उदकप्रियाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारागमशास्त्रज्ञाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपरमानन्दाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपरसित्स्वराजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारकर्णताडङ्गाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारकरुणार्णवाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारक्रियासामर्थ्याजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारक्रियाकारिण्यै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारतन्त्रचतुराजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काराध्वरदक्षिणाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारमालिकाहाराजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारसुमुखस्मिताजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारदेहनलजाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारस्तनमण्डिताजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारबीजस्मरणाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारभ्रूविलासिन्यै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपुस्तककराजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारधनवर्धिन्यै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारक्रियासन्तुष्टाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारक्रियासाक्षिण्यै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारवेदिकान्तस्थाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारमुकुटोज्ज्वलाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारभवनावेकाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपदरञ्जकाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारधान्यविभवाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारभववैभवाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारवैभवोत्साहाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारभवरञ्जकाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारयोगसन्तुष्टाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारयोगसंस्थिताजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारभाग्यनलजाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारभाग्यदायिन्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काररत्नसौवर्णायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारस्वर्णशृङ्खलायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारशङ्कनाथज्ञायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारशिखिवाहनायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपर्वतारूढायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारप्राणसाक्षिण्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपर्वतान्तस्थायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपुरमध्यकायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काररविमध्यस्थायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काराम्बरचन्द्रिकायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारगगनाकारायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारव्योमतारकायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारविश्वजनन्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपुरपालिन्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारविश्वनलजायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारेक्षुरसप्रियायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारविश्वमध्यस्थायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारक्षितिमर्षिण्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारविश्वसान्निध्यायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारस्वर्गवासिन्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारविश्वसारज्ञायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारलोकनिर्मात्रे नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारविश्वसामर्थ्यायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारवडवासिन्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारकुलसन्तुष्टायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारकुलसान्निध्यायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारकुलमोहिन्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारकुलतन्त्रज्ञायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारकुलरूपिण्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारकालिबलतायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारकुलसाक्षिण्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारकालिकापूर्णायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारकुलन्वितायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारकुलकर्मज्ञायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारणप्रियायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारमेघनिनाथायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारगडिमेकलायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारसच्चिदानन्दायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कार आत्मस्वरूपिण्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारनिष्कलाकारायै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सक लह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारपरमात्मिकायै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारब्रह्मनलजाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारब्रह्मरूपिणी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारसिद्धविमलाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारश्रीमनोहराजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारपरमानन्दाजी नमः। ॐ ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं श्रीमनोहराजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारपरमानन्दाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारज्ञानरूपिणी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारवेदपठनाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं काराम्भोधिचन्द्रिकाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारविहकावेकाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं काराचरणश्चराजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारत्वन्त्वनिर्ध्वन्त्वाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारागमनिर्मलाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारशङ्करनिःशङ्काजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारचित्स्वरूपिणी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारसुगुणागाराजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारसुगुणोत्तमाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारागमसन्तुष्टाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारागमपूजिताजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारागमनैपुण्याजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारागमसाक्षिण्यै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारागमतत्त्वज्ञाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारागममन्त्रस्थाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारागमवर्धिन्नी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारागमधाजिन्नी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारवामनलजाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारणिधिधाजिन्नी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारवृक्षभकाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारवृक्षवाहिन्नी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारजीवसायुज्याजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ओं ह्रीं कारसरपञ्जराजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारमुक्तिसाम्राज्याजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारेन्दुसमप्रभाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारतारकाहाराजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारदरुवासिन्नी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारवेदतत्त्वज्ञाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं काराद्भुतवैभवाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारोपनिषद्वाक्याजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारोपनिषत्सृताजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारोपनिषत्साराजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारोपनिषत्सुदाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारक्षेत्रलजाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारक्षेत्रनर्मिताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारक्षेत्रालङ्काराजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारक्षेत्रभालिन्नी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारस्वर्णबिम्बस्ताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारस्वर्णभूषणाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारस्वर्णमुकुटाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारस्वर्णविग्रहाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं आन्धोलिकारूटाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कार आन्धोलिका प्रियाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारशशिबिम्बस्ताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारशशिभूषणाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारबिन्दुसन्तुष्टाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारामृतदाजिन्नी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारबिन्दुरलजाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारामृतरूपिण्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारत्रिगुणाकाराजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारत्रयलोचनाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारत्रयनामस्ताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारत्रिदिवेश्वरजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारमध्यनलजाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काराक्षरन्विताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काराक्षरमन्त्रज्ञाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काराक्षरसाक्षिण्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काराक्षरसंयुक्ताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काराक्षररूपिण्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काराक्षरसारज्ञाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काराक्षरवर्धिन्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काराक्षरनामान्तस्ताजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काराक्षरकारिण्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काराक्षरसन्तुष्टाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं काराक्षरमालिकाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारज्योतिषप्रज्ञाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारज्योतिरूपिण्यै नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारस्वरूपज्ञाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारयाजुषी प्रियाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारसामश्रवणाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारादर्पणात्मिकाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारोद्फलवेदज्ञाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारप्रणवात्मिकाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारकोसनलजाजी नमः। ऐं काजे ई लह्रीं क्लीं सकः लह्रीं सौः सकलह्रीं ॐ ऐं ह्रीं श्रीं ह्रीं कारादर्शबिम्बिकाजी नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकः ह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारमणिदीप्तार्चुषे नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकः ह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारमधुरेश्वर्यै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकः ह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारशब्दश्रवणायै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकः ह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारार्थविचारिण्यै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकः ह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारदर्गवादज्ञायै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकः ह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारकवचान्वितायै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकः ह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारयोगसारज्ञायै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकः ह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारप्राणनायिकायै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकः ह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारप्रलयाकारायै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकः ह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारपरमुक्तिदायै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकः ह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारराजमातङ्क्यै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकः ह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारललिताम्बिकायै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकः ह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारदारकब्रह्मणे नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकः ह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारपरसौख्यदायै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकः ह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारभुवनाम्बिकायै नमः। ऐं काये ई लह्रीं क्लीं सकः लह्रीं सौः सकः ह्रीं ओं ऐं ह्रीं श्रीं ह्रीं कारभुवनेश्वर्यै नमः। नानाविधानि परिमलपत्रपुष्पाणि सौभाग्य पञ्चदशी मन्त्रपल्लभुवनेश्वरी त्रिशति नामार्चनं सम्पूर्णम्। ॐ आब्रह्मकेडचरणी वर्णाश्रमजाजिनी निजाज्ञारूपनिगमा पुण्या पुण्यबलप्रदे श्रुतिशीवन्तसिन्धूरीगतपादां जदूलिके श्रुतिशीवन्तसिन्धूरीगतपादां जदूलिके सकलागमसन्तोषशक्तिसम्पुटमुक्तिके पुरुषार्थप्रदे पूर्णे भोगिनी भुवनेश्वरी अम्बिके अनादिनिधने हरिब्रह्मेन्द्रसेविते नारायणी नादरूपा नामरूपविवर्जिते ह्रीङ्कार्यै नमो नमः। ओं सौभाग्य भुवनेश्वरी अम्बाजी नमो नमः। नानाविधपरिमलपत्रपुष्पाञ्जलिं समर्पयामि धूपदीपनैवेद्यातिनाराध्य। ॐ दोर्भिदोर्वदोर्वन्दन्दोर्वदिञ्जोः स्वान्दोर्वदितन्दोर्वजं वजन्धोर्वावस्त्वं देवानामसि सस्मितमं वपृतमं दुष्टतमं वन्नितमं देवहूतमहृतमसि आग्राणार्थमगनाशनगुरोजं नासिकाजां सुगन्धरूमाग्रापजामि साध्यं त्रिवत्तिसंयुक्तं मन्निना योजितं मजा गृहाणमङ्गलं दीपं त्रैलोक्यतिमिरापहम् ज्ञानप्रदोज दीपं दर्शयामि धूपदीपानन्तरमाचमनीयं समर्पयामि प्रोक्षपरिशुद्ध्य अमृते अमृतोद्भवे अमृतेश्वरि अमृतप्रहिणे अमृतं प्रासिक प्रासिक स्वाहा सौभाग्यभुवनेश्वर्यै स्वाहा। इदम् अमृतोपहारं गुहान्नं निवेदयामि। महागणपते सुब्रह्मण्याय नमः। सुविद्यावाञ्छालप्रदा महागणपते नमः। बालात्रिसुन्दर्यै नमः। वाराह्यम्बाजय नमः। भैरवाय नमः। आदित्या नवग्रहदेवताभ्यो नमः। नमः। साम्बपरमेश्वराय नमः। श्रीविद्या ललिता महासुन्दरी सौभाग्यभुवनेश्वरी पराभट्टारिकायै स्वाहा। इदम् अमृतोपहारं निवेदयामि। अनन्तरमाचमनीयं समर्पयामि। ॐ ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां। ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः। ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरालाय नमः। ॐ सत्यो जातं प्रपद्यामि सत्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवत्स्वमां भवोद्भवाय नमः। ॐ सत्यो जातं प्रपद्यामि सत्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवत्स्वमां भवोद्भवाय नमः। ॐ चन्द्रमा मनसो जातः दत्तो सूर्यो अजायता प्रकादिन्द्रस्ताग्निश्च प्राणाद्वायुरजायत। ॐ वाजुस्तागुम् अग्रे प्रमुमोक्तो देवाः। ॐ राजाधिराजाय प्रसङ्ख्यशासिने नमो वयं वैः श्रवणाय कुर्महे। समे कामान् कामकामाय कामेश्वरो वैः श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति या भूरि पर्जन्यस्यायतनो आयतनवान् भवति। सौभाग्यगुणेश्वरजी नमो नमः। ॐ यज्ञेन यज्ञमयजन्त देवाः तानि कर्माणि प्रथमान्त्यासन्। ॐ केतुं गृह्णन्न केतवे प्रेतो प्रजापेतसे समृढत्वे जायताः। ॐ भूर्भुवः स्वाहा। फलेन फलितं सर्वं त्रैलोक्यं च चराचरं बलस्यास्य प्रदानेन सबलास्तवनोरताः। ॐ सौभाग्यभुवनां भारी नमो नमः। इदम् अमृतोपहारं नारिकेलगन्धभुजम् सौभाग्यभुवनेश्वरजी नमो नमः। महागणपते सुब्रह्मण्यार्वासी विद्या वंशाकल्पता महागणपते भालाद्रिसुन्दरजी नमः। महावाराह्यमहाजी नमः। भैरवाय नमः। नमः नमः। महानन्दिकेश्वराय नमः। परमेश्वराय सौभाग्यभुवनां भाजी नमो नमः। नारिकेलगन्धध्वजकदलीफल दाडिमीफलं सर्वत्र सजामि। अनन्तरमासं भूर्भुवस्सुवः पूर्वीव्रतमादित्यं नागवल्लिकलेपं कर्पूरशोणसंयुक्तं ताम्बूलं प्रतिगृह्यतां कर्पूरताम्बूलं ते भजामि। अनन्तरमादमनीयं समर्पयामि। कर्पूरज्योतिः। ॐ बहुष्पै बह्वस्वाजै बह्वदाभिकाजै बहुव्रीह्यवाजै बहुमासजलाजै बहुहिरण्याजै बहुहस्तिकाजै बहुदासपूरुषाजै रजनज्यै पुष्टिमध्यै बहुरायस्फोढाजै राधाः। ॐ हृल्लेखाजै विद्महे भुवनेश्वरी धीमहि तन्नः प्रचोदयात्। ॐ सर्वस्याब्जै सर्वस्य सर्वमेव तेनाप्नोति सर्वं जयति। ॐ गणेशस्कन्दधरणिवातङ्गी भुवनेश्वरी भद्रकाली नमस्तुभ्यं चामुण्डायै सुमङ्गलम्। सौभाग्यभुवनेश्वर्यं भाजी नमो नमः। कर्पूरनीराजनं सन्दर्शयामि। अनन्तरमाचमनीयं समर्पयामि। दिव्यरक्षां धारयामि। ॐ हर। Please take the Panchamuga Karpura Arati. योपां पुष्पं वेद पुष्पवान् प्रजावाहन् पशुमान् भवति। चन्द्रमा वाभां पुष्पं पुष्पवान् प्रजावाहन् पशुमान् भवति। यजेवं वेद योपामायतनं वेद आयतनवान् भवति। पुष्पमग्निर्वाजुरसौ वै तपन् चन्द्रमा नक्षत्राणि पर्जन्यः संवत्सरो पापामायतनम् आयतनवान् भवति। यः संवत्सरस्यायतनं वेद आयतनवान् भवति। आभो वै संवत्सरस्यायतनम् आयतनवान् भवति। यजेवं वेताजोहोत्सुनाभं प्रतिष्ठितां वेधावृत्येव तिष्ठति। राजाधिराजाय प्रसङ्ख्यशाहिने नमो भुजं वैः श्रवणाय कुर्महे समे कामान् कामकामाय भक्ष्यं कामेश्वरो वैः श्रवणो ददातु कुबेराज वै श्रवणाय महाराजाय नमः। यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य परस्य महेश्वरीः सौभाग्यभुवनेश्वर्यं भाजी नमो नमः। वेदोक्तमनुरूपाञ्जलिं समर्पयामि। समस्तराज्ञी योपचारान् समर्पयामि। अनजा पूजजा सौभाग्यभुवनेश्वर्यं भा प्रीयताम्। वक्त्रां जय भाग्यलक्ष्मीः करतलकपले सर्वदा धान्यलक्ष्मीः दूर्दण्डे वीरलक्ष्मीः हृदयसरसिजे पूर्णकारुण्यलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मी सरसगुणगणाडम्बरे कीर्तिलक्ष्मीः जिह्वाग्रे सत्यलक्ष्मीः भवतु मम सदा सर्वसाम्राज्यलक्ष्मीः। श्रियमेवावरुन्धे सीते वाधे पुनर्निवेद्याः क्षेमो वैराष्ट्रस्य सीतो वातः क्षेममेवावरुन्धे इन्द्रस्तोमं पिबतु क्षेमो अस्तु नः मङ्गलानि भवन्तु। सौभाग्यभुवनेश्वरिम्बिका प्रसादफलसिद्धिरस्तु। Please take the Mahaprasada of today's ritual, Bhuvaneshwari Trisarthi Puja. Please take the Prasada. So, we successfully completed the Day 3 Vasanta Navaratri special. Saubhagya Panchakshari Mantra Pallava Bhuvaneshwari Trisati Puja. We specially thanks our registered devotees who participated this event and made more auspicious. Thanks for choosing us. Thanks for watching. Thanks for your participation.